हरिकृष्णः श्रीमद्भगवद्गीता चेप्टर् Chapter टेन् वाल्स् नम्बर् ट्वेन्टि नैन् अनन्तश्चास्मि नाकानां वरुणो या दसामहं पितॄणा मर्यमा चास्मि यमः संयमतामहम् अनन्तश्चास्मिनाका वरुणो यादसामहं पितृरामर्यमाचास्मि यमः या संयमतामहम् अनन्तश्चास्मिना वरुणो यादसामहम् पितृणामचास्मे याम संयमताम या अनेक फणों वाले नागों में मैं अनंत हूँ और जलचरों में वरुण देव हूँ मैं पितरों में अर्यमा हूँ तथा नियमों के निर्वाहकों में मैं मृत्युराज यम हूँ